श्रुतिस्मृतिर्पुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। श्रीगुरुवाष्टकम्। शरीरं स्वरूपं तथा वा कलत्रं यशच्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं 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 कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं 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 षडाङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं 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 विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मतो न चान्यः मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं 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 क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं यशो मे गतं देक्षु दानप्रतापात् जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं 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 न भोगे न योगे न वावाजिराजौ न कान्तामुखेनैव वीतेषु चित्तं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं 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 ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्गे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं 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 गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूर्पतिर्ब्रह्मचारी च गेहि लभेत् वाञ्छितार्थं पदं ब्रह्म संज्ञं लभेत् वाञ्छितार्थं पदं ब्रह्म संज्ञं गुरोः
मनो यस्य लग्नम्। इति श्रीगुर्वाष्टकं सम्पूर्णम्।